शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च